ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्ये ओम नमः शिवाय। ओम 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 श्री गुरुभ्यो नमः। मोगिलचल्ल वेणुगोपाल दत्तात्रेय नमः। ओम राम दत्तात्रेय नमः। ओम श्री कृष्णाय नमः। श्री गिरिधार्यष्टकम्। त्रैलोक्यलक्ष्मीमदभृच्छुरेश्वरो यदा गणैरन्तकरैर्वहर्षः तदा करोद्यस्वबलेन रक्षणं तं गोपबालं गिरिधारिणं भजे। त्रैलोक्यलक्ष्मीमदभृच्छुरेश्वरो यदा गणैरन्तकरैर्वहर्षः तदा करोद्यस्वबलेन रक्षणं तं गोपबालं गिरिधारिणं भजे। यं पाययन्ती मधिरुह्य पूतनां तन्यं पपौ प्राणपरायण शिशुः जगानवातायितदैत्यपुङ्गवं तं गोपबालं गिरिधारिणं भजे। नन्दव्रजं जल्स्वरुचेन्दिरालयं चक्रे दिगीशान्तिविमोहवृद्धये गोगोपगोपे जनसर्वसौख्यं तं गोपबालं गिरिधारिणं भजे। यं कामद्रोग्धि गगनावृतैर्जलैः प्रजातिराज्ये मुदिताभ्यषिञ्चत गोविन्दनामोत्सवक्वक्लुध्वजौकसां तं गोपबालं गिरिधारिणं भजे। यस्याननाब्जं वज्रसुन्दरी जना दिनक्षये लोचन षट्पदैर्मुदा पिबन्त्यधीरा विरहातुराभृशं तं गोपबालं गिरिधारिणं भजे। बृन्दावने निर्जरबृन्दवन्दिते गाश्चारजन्यः कलवेणुनिस्वनः गोपाङ्गना चेत्तविमोहमन्मद तं गोपबालं गिरिधारिणं भज। यस्मात्मलीलारसदित्वया सता आविश्यकाराग्निकुमारविग्रहं श्रीवल्लभाद्वानुसृतैकपालक तं गोपबालं गिरिधारिणं भज। गोपेन्द्रसूनोर्गिरिधारणोऽष्टकं पठेदिदं यस्तदरङ्गमानसः समुच्यते दुःखमहर्नवादृशं प्राप्नोति दास्यं गिरिधारिणे ध्रुवम्। प्रणम्य सम्प्रार्थयेते तवाग्रत त्वदग्रिरेणुं रघुनाथनामक श्रीविठ्ठलानुग्रहलब्धसन्मति तत्पूरयैतस्य मनोरथार्णवम् इति श्रीरघुनाथप्रभुकृत श्रीगिरिराजदार्यष्टकं सम्पूर्णम्। ओम श्री कृष्णाय नमः। श्री गिरिराज धार्यष्टकम्। भक्तोऽभिलाषितचरितानुसारि दुग्धोऽधिचौर्येण यशो विसारि कुमारतानन्दितघोषनारि मम प्रभो श्रीगिरिराजधारी। व्रजाङ्गना वृन्द सदा विहारि
अङ्गैर्गुहाङ्गारतमोपहारि क्रीडारसावेशतमोभिसारि मम प्रभु श्रीगिरिराजधारि वेणुस्वनानन्दितपन्नगारि रसातलानृत्यपदप्रचारि क्रीडन् वैयास्याकृतिदैत्यमारि मम प्रभु श्रीगिरिराजधारि पुलेन्ददारायितशम्बरारि रमासमोदारदया प्रकारि गोवर्धने कन्दफलोपहारि मम प्रभु श्रीगिरिराजधारि कलेन्दजाकूलधुकूलहारि कुमारिका कामकलावतारि वृन्दावने गोधनवृन्दचारि मम प्रभु श्रीगिरिराजधारि व्रजेन्द्र सर्वाधिकशर्मकारि महेन्द्रगर्वाधिकगर्वहारि वृन्दावने कन्दफलोपहारि मम प्रभु श्रीगिरिराजधारि मनः कलानादतमो विदारि वंशीरवाकारि तत्कुमारि रासोत्सवोद्वेलरसाब्दिसारि मम प्रभो श्रीगिरिराजधारि मत्तद्विपोद्दामगतानुकारि लुण्टत्प्रसूना प्रपदीनहारि रामारसस्पर्शकरप्रसारि मम प्रभो श्रीगिरिराजधारि श्रीमद्वल्लभाचार्यविरचितं श्रीगिरिराजधार्यष्टकं सम्पूर्णम्। ॐ श्रीकृष्णाय नमः। ॐ श्रीकृष्णाय नमः। श्री गोकुलाष्टकम्। श्रीमद्गोकुलसर्वस्वं श्रीमद्गोकुलमण्डनं श्रीमद्गोकुलतृप्ततदुत्तरा श्रीमद्गोकुलजीवनं श्रीमद्गोकुलमात्रेशः श्रीमद्गोकुलपालकः श्रीमद्गोकुललीलाब्धिः श्रीमद्गोकुलसंश्रयः श्रीमद्गोकुलजीवात्मा श्रीमद्गोकुलमानसः श्रीमद्गोकुलदुःखग्नं श्रीमद्गोकुलवीक्षितः श्रीमद्गोकुलसौन्दर्यं श्रीमद्गोकुलभक्तपालं श्रीमद्गोकुलगोप्राणा श्रीमद्गोकुलकामदः श्रीमद्गोकुलराकेशः श्रीमद्गोकुलतारकः श्रीमद्गोकुलपद्माणिः श्रीमद्गोकुलसंस्तुतः श्रीमद्गोकुलसङ्गीतः श्रीमद्गोकुललास्यकृत् श्रीमद्गोकुलभावात्मा श्रीमद्गोकुलपोषकः श्रीमद्गोकुलवृत्सान्दाः श्रीमद्गोकुलसंहृतः श्रीमद्गोकुलदृक्पुष्पाः श्रीमद्गोकुलमोदितः श्रीमद्गोकुलगोपीशः श्रीमद्गोकुललालितः श्रीमद्गोकुलभोग्यश्री श्रीमद्गोकुलसर्वकृत् इमानि श्रीगोकुलेशनामानि वदनी मम वसन्तु सन्ततं चैव लीला च हृदये सदा इति श्रीमद्विठ्ठलेशाचार्यकृतं श्रीगोकुलाष्टकं सम्पूर्णम्। श्रीकृष्णाय नमः। ॐ श्रीकृष्णाय नमः।
ఓం శ్రీకృష్ణాయ నమః. శ్రీ గోకులేశాష్టకం. నందగోపభూపవంశభూషణం విదూషణం భూమిభూతిభూరిభాగ్యభాజనం భయాపహం ధేనుధర్మరక్షణావతీర్ణ పూర్ణ విగ్రహం నీలవారివాహకాంతి గోకులేశమాశ్రయే. గోపబాలసుందరీ గణావృతం కళానిధిం రాసమండలీ విహారకారి కామసుందరం పద్మయోని శంకరాది దేవ బృందవందితం నీలవారివాహకాంతి గోకులేశమాశ్రయే. గోపరాజరత్నరాజిమందిరానురింగణం గోపబాలబాలికా కళానురుద్ధగాయనం సుందరీ మనోజ భవభాజనంబుజాననం నీలవారివాహకాంతి గోకులేశమాశ్రయే. కంసకేశి కుంజరాజదుష్టదైత్యధారణం ఇంద్రసృష్ట వృష్టివారివారణోద్ధృతాచలం కామధేనుకారితాభిధానగానశోభితం నీలవారివాహకాంతి గోకులేశమాశ్రయే. గోపికా గృహంత గుప్త గమ్య చౌర్య చంచలం దుగ్ధభాండభేద భీత లజ్జితాస్య పంకజం ధేనుధూళి ధూసరంగ శోభిహార నూపురం నీలవారివాహకాంతి గోకులేశమాశ్రయే. వత్సధేను గోపబాల భీషణస్య వైష్ణిమపం పంకేగి పంచపించ కల్పితావతం సశోభితాననం వేణునాదమత్తఘోష సుందరీ మనోహరం నీలవారివాహకాంతి గోకులేశమాశ్రయే. గర్వితామరేంద్ర కల్పకల్పితాన్న భోజనం శారదారవింద బృంద శోభిగం హంసజారతం దివ్యగంధలుబ్ధ భృంగ పారిజాత మాలినం నీలవారివాహకాంతి గోకులేశమాశ్రయే. వాసరావసాన గోష్ఠగామి గోగణానుగం దేనుదోహ దేహ గేహ మోహ విస్మయ క్రియం స్వీయ గోకులేశ దాన దత్త భక్త రక్షణం నీలవారివాహకాంతి గోకులేశమాశ్రయే. ఇది రఘునాథాచార్య విరచితం శ్రీ గోకులేశాష్టకం సంపూర్ణం. ఓం శ్రీకృష్ణాయ నమః. ఓం శ్రీకృష్ణాయ నమః. ఓం శ్రీకృష్ణాయ నమః. గోపాలస్తవం. येन मीनस्वरूपेण वेद संरक्षिता पुरा स एव वेद संहर्ता गोपालः शरणं मम. येन मीनस्वरूपेण वेद संरक्षिता पुरा स एव वेद संहर्ता गोपालः शरणं मम. गोपालः शरणं मम. पृष्ठेय कूर्मरूपेण दधाराधरणीतलं स एव सृष्टिसंहर्ता गोपालः शरणं मम. वराहरूपसम्भूत्वा दंष्ट्रादंसाग्रेयो महीन्द्रदधौ स भूमिभारहरणो गोपालः शरणं मम. जग्राहायो नृसिंहस्य रूपं प्रह्लादहेतवे सयोद्धुमुद्धतः सम्य गोपालः शरणं मम. येन वामनरूपेण वञ्चितो बलिभूमिपः स एव गोपनारीभिर्गोपालः शरणं मम. येनेयं जामदग्नेन पृथ्वीने क्षत्रियकृता अयेव क्षत्रियहितो गोपालः शरणं मम. आशास्यो दशरथिना येन रामेण मारितः प्रपञ्चास्य प्राप्तबलो गोपालः शरणं मम. कालिन्दीकर्षितायेन भूपराग्रामरूपेण कौतुक तज्जलक्रीडानासक्तो गोपालः शरणं मम.
येन बौद्धस्वरूपेण लोकः पाषण्डमर्पिता स एव पाषण्डहरो गोपाल शरणं मम गमिष्यन्ति क्षयं येन राक्षसः कल्किरूपिणः सराक्षसगते दाता गोपाल शरणं मम गोवर्धनो गिरिर्येन स्थापितः कञ्जवत्करे उलूखलेन नसितो गोपाल शरणं मम एकादशरूपदं नामावलिं योलुके धृति कृष्णप्रसादयुक्तश्च स याति परमां गतिम् इति रघुनाथाचार्यविरचः श्रीगोपालस्तवः सम्पूर्णं लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु। शांति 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 स्वस्ति।